सच्चिदानन्दरूपे त्वं मूळ प्रकृतिरूपिणी हिरण्यगर्भरूपे त्वं प्रसन्ना भव सुन्दरी प्रसन्ना भव सुन्दरी तेजस्वरूपे परमे परमानन्दरूपिणी द्विजातीनां जातिरूपे प्रसन्ना भव सुन्दरी प्रसन्ना भव सुन्दरी नित्ये नित्यप्रिये देवी नित्यानन्दस्वरूपिणी नित्यानन्दस्वरूपिणी सर्वमङ्गलरूपे च प्रसन्ना भव सुन्दरी प्रसन्ना भव सुन्दरी सर्वस्वरूपे वित्राणां मन्त्रसारे परात्परे मन्त्रसारे परात्परे सुखदे मुख्यदे देवी प्रसन्ना भव सुन्दरी प्रसन्ना भव सुन्दरी पितृपापे ध्वजाय ज्वलदग्निशिखोपमे ज्वलदग्निशिखोपमे ब्रह्मतेजः प्रदे देवी प्रसन्ना भव सुन्दरी प्रसन्ना भव सुन्दरी कायेन मनसा वाचा यत्पापं कुरुते नरः यत्पापं कुरुते नरः तत्त्वस्मरणमात्रेण तत्त्वस्मरणमात्रेण भस्मीभूतं भविष्यति भस्मीभूतं भविष्यति।